विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदानेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता भवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टस्थविष्ठ स्थविरोधवः अग्राह्यः शाश्वत कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धामा पवित्रं बलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विघ्नमिदन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धिः सर्वादिरच्युतः वृषाकपिरमेया सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वराहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतापृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोहः शुचिरूजितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः अनिर्देशवपुः श्रीमानमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सतागतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापति मरीचिर्दमनोहस सुपर्णो भूजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् शिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामं सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधिः वृद्धनीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्
आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृत् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो ननः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सद्धितः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नेकरूप बृहद्रूपः शिपिविष्ट प्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापनः रक्तस्वष्ट्रक्षरो मन्त्रश्चन्भांशुर्भास्करद्युतिः वहृतांशुद्भवो भानुशशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन् पावनो नलः कामः कामकृत्कान्त कामकामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सवसृजिवनङ्कजत् वृष्को विशिष्टः शिष्पृष्टः शिखुब्धेन कुशो वृषः आगभातो जतिपर्दा वश्मबाहुर्मदीगयः उच्चतः पकिता नानः कालभूवासमानुजः उभामित्ररतिष्ठारं कमत्वा अतिष्कृतः सकन्दः सकन्दकरो कुर्यो गरुडो वायुवाहनः वासुदेवरूपहत्तानुरोगिदेवो पुरन्दरः अशोकस्तारमस्तार शुभः शौर्यर्जनेश्वरः अनुकूलशतावरतः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पदोदर्भ शरीरभि मन्थिरत्थो विद्धा महाशोकरुणध्वजः पादशरतो भीन समरेन्दु प्रमिदनि सर्वलक्षणलक्षण्णा लक्ष्मं वासविकिञ्जयः नक्षरो रोहितो मार्गो हेतदामादरसः मणिवरो महाभागो हरभवाननित्याशनः पद्मद शोकरो देव शरीधरः परमेश्वरः करणं कारणं कर्तादिकम्पाकवनाभुवः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परद्धि परमस्पष्टस्तुष्ट पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्नो धर्मविदुत्तमः वीरकुण्ठः पुरुषः हरण प्राणदः प्रणवः प्रभुः हरिण्यवरभः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः मघः सुदर्शनः काल परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महोधनः अनिर्विन्नस्तविष्ठो ऊर्ध्वमयूपो महामभः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञडिज्यो महेजश्च प्रकोः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म सुघोष सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः
स्वापनः स्ववशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरम् अक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानदन्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोम पुरुजित् पुरुः सत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिष्योऽन्तकः अजो महारः स्वाभाव्योजिता मित्रः परमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुरुयो गभीरो गहनो बुद्धश्च प्रगदाधरः वेधास्वाङ्गोजितः कृष्णोधिरः सन्तर्षणो च्युतः रुणुनो वारुणो वृक्षः पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिः सत्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणं प्रदगा दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः दिविस्पृत्रिशामासामग सामनिर्वाणं भेषजम ऋषभसंन्यासकृच्छ्रव शापो नश्चाशापि परायरहो शुभमां दशान्तिदः शस्ताबोधकुमरिः शयः गहितो गोपतिर्वत्ता विशखाक्षो अशक्तयः विनिवर्तिनि गुरुक्ताता संक्षेपक्षेमकृच्छिवः श्रीवत्सवर्ष श्रीवास श्रीपतः श्रीमकामरः श्रीर्दः श्रीशः श्रीनिवासः श्रीदिदः श्रीकामरः श्रीधरः श्रीधरः श्रियः शानालोकित्रयाशयः स्वच्छसुन्दः शतानन्दो मन्दिरज्योतिर्गणेश्वरः तुजिताभिते आत्मा साङ्गीतुश्चिन्न संशयः बुधिरनः सर्वतश्चक्षुरनीश षष्ठतस्किरः कोशरो को देवि शोकशोतनाशिनः अर्चिष्मानर्चितः कुन्दो विशुद्धात्मा विशोदवः अविरुद्धो प्रतिरत तत्त्वं नो मतविक्रमः कालमेदिनिहावीरः शोरेशोरजयेश्वरः विलोकात्मकृणोऽभीशः केशवः कृषिः हरिः कामदेव कामपाहल कामीकान्त कृतागमा अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मवित् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः
वसुप्रदो वासुदेवो वसुः वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु इलिलो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किं यत्तत्पदम् उत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरच्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः गजो वृषो द्युतिधर सर्वशस्त्रभृतान्वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपातर समावर्तो निवित्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा पूर्वकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दः कुन्दम् परजम्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतसिद्धः शत्रुजिच्छत्रुतापनः निग्रोधो बुम्बरोऽश्वत्थश्चानुरान्ध्रनिषूदन सहस्रार्चिः सप्तजिह्व सप्तैधाः सप्तनाः अमूर्तिरनघोचिन्त्यो व्योभिर्भयनाशनः आयुर्बृहत्कृश स्थूलो गुणर्भिन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षाम सुपर्णो वायुवाहनः अभिद्ररो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय हर्यार्होरः यत्कृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुक्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः मिहिर्विन्नः सदा मर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमयोर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणावरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्पारणो दुष्कृतिः पुण्यो अस्वप्ननाशनः
वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमनुयुरभयापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिल्यो धाता पुष्पहासः प्रजागडः पूर्वगः सत्पथाचारः करणगः प्रणवः पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञन्दो यज्ञवाहनः यज्ञभद्यज्ञपत्यज्ञे यज्ञभक्त्यज्ञशाननः यज्ञागभुद्यज्ञभोग्यमन्नमत्पादायैव च आत्मयोनिसयञ्जातो व्यर्थानः सामदायनः दोगदीनं गणः सष्टा शपीशः पापनाशनः शम्भगन्धन्नते च क्लेशारः न ब्रह्मागणागणः रघोमपानिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमालिगदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु